अधश्चोर्ध्वम् प्रसितास्तः शाखा गुणा प्रवृद्धा विषय प्रवाला अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनिमनुष्य लोके अधश्चोर्ध्वम् प्रसितास्तः शाखा गुणा प्रवृद्धा विषय प्रवाला अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनिमनुष्य लोके अधश्चोर्ध्वम् प्रसितास्तः शाखा गुणा प्रवृद्धा विषय प्रवाला अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनिमनुष्य लोके अधश्चोर्ध्वम् प्रसितास्तः शाखा गुणा प्रवृद्धा विषय प्रवाला अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनिमनुष्य लोके अधश्चोर्ध्वम् प्रसितास्तः शाखा गुणा प्रवृद्धा विषय प्रवाला अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनिमनुष्य लोके अधश्चोर्ध्वम् प्रसितास्तः शाखा गुणा प्रवृद्धा विषय प्रवाला अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनिमनुष्य लोके अधश्चोर्ध्वम् प्रसितास्तः शाखा गुणा प्रवृद्धा विषय प्रवाला अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनिमनुष्य लोके अधश्चोर्ध्वम् प्रसितास्तः शाखा गुणा प्रवृद्धा विषय प्रवाला अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनिमनुष्य लोके अधश्चोर्ध्वम् प्रसितास्तः शाखा गुणा प्रवृद्धा विषय प्रवाला अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनिमनुष्य लोके अधश्चोर्ध्वम् प्रसितास्तः शाखा गुणा प्रवृद्धा विषय प्रवाला अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनिमनुष्य लोके अधश्चोर्ध्वम् प्रसितास्तः शाखा गुणा प्रवृद्धा विषय प्रवाला अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनिमनुष्य लोके अधश्चोर्ध्वम् प्रसितास्तः शाखा गुणा प्रवृद्धा विषय प्रवाला अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनिमनुष्य लोके